यायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम् नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम् नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम् नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम् नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम् नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम् नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम् नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम् नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम् नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे। परे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया। नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। रसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। तवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। तवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। तवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। तवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। तवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। तवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। तवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। तवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। तवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। तवाधारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे। अपरे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले सहासमयायलास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाया सनादाभ्यां जग्ने जनकजननीमज्जगदिदम्। नवाधारे मूले। सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्। नवादारे मूले सहासमयाय लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयाय सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम्।